दशगं मुपद् चक्रेण सम्यदिहधो बिबलिर्महात्मा चुक्रेण जीविदनुक्रधुवर्तिदोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रेव तव चक्रमुघादभीतः पुत्रार्तिदर्शनपदादधिर्विषण्णा तं कास्यभं निजपदिं चरणं प्रभन्ना त्वत्पूजनं तदुदिधं हि भयोव्रदाख्यं सात्वादशागमसरत्त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमदेरमुष्याः शामच्चतुर्भुजवभुस्वयमाभिराशीयि नम्रां च तामिकभवद्धनयो भवेयं कोप्यं मधीक्षणमिति प्रलपन्न त्वं कास्य भेतपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुदो विदात्रा प्रासूदच प्रगडवैष्णवधिव्यरूपं सा त्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षदि पुष्पवर्षैः हर्षाकुले सुरकुले कृतदूर्यघोषे पत्वाञ्जलिं जय जयेदिनुदप्पिदृप्यां त्वं दक्षिणे पडुदमं बडुरूपमाताः धावत्प्रजापतिमुखैरुभनीयमौञ्जी तण्डाजिनाक्षवलयाधिभिरक्ष्यमाणः ते दीप्यमान बभुरीसकृदाग्निकार्यः त्वं प्रास्थिधापलिगृहं प्रकृदा स्वमेधं कात्रेण भाविमगिमोऽसि दगौरवं प्राक् व्याभृणधेवधरणीं सलयन्नयासीः छत्रं परोष्मदिरणात्तमिवाददानो दण्डं च दानभजनेष्विव सन्निधातुं तां नर्मदोत्तरधेहयमेदशालाम् आसे दुषि तव रुद्धनेत्रैः पास्वान् किमेषदगनोऽनुसनत् कुमारो योगीनुकोऽयमिति चुक्रमुगै च संज्ञे आनीदमाशुपृगुभिर्मखसा विभूदैः त्वां रम्यरूपमसुरः पुलकाभृताङ्गः भक्त्या समेत्य सुहृदी परिपूज्य बाधौ दत्तो यमन्वद्रुतमूर्तनिधितं प्रह्लादवंसजतया क्रदुभिर्द्विजेषु विश्वासधोनुतदितं तिदिजो बिलेबे यत्ते पदाम्बुगिरिसस्यशिरो बिलाल्यं सत्वं विभो गुरुपुरालयपालयेताः नारायणगिलगुरो भगवन् नमस्ते